ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। दशमोऽध्यायः, चाप्टर् 10, दुर्गासप्तशती। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ ऋषिरुवाच। ॐ ऋषिरुवाच। ॐ ऋषिरुवाच। ॐ ऋषिरुवाच। निशुम्भं निहतं दृष्ट्वा। निशुम्भं निहतं दृष्ट्वा। निशुम्भं निहतं दृष्ट्वा। निशुम्भं निहतं दृष्ट्वा। भ्रातरं प्राणसम्मितम्। भ्रातरं प्राणसम्मितं। भ्रातरं प्राणसम्मितं। भ्रातरं प्राणसम्मितम्। हन्यमानं बलं चैव। हन्यमानं बलं चैव। हन्यमानं बलं चैव। हन्यमानं बलं चैव। शुम्भः क्रुद्धोऽब्रवीद्वचः। शुम्भः क्रुद्धो ब्रवीद्वचः। शुम्भः क्रुद्धो ब्रवीद्वचः। शुम्भः क्रुद्धो ब्रवीद्वचः। बलावलेपदुष्टे त्वम्। बलावलेपदुष्टे त्वं। बलावलेपदुष्टे त्वं। बलावलेपदुष्टे त्वं। मा दुर्गे गर्वमावह। मा दुर्गे गर्वमावह। मा दुर्गे गर्वमावह। मा दुर्गे गर्वमावह। अन्यासां बलमाश्रित्य। अन्यासां बलमाश्रित्य। अन्यासां बलमाश्रित्य। अन्यासां बलमाश्रित्य। युध्यसे चातिमानिनि। युध्यसे याति मानिनि। युध्यसे याति मानिनि। युध्यसे याति मानिनि। देव्युवाच। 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 एकैवाहं जगत्यत्र। एकैवाहं जगत्यत्र। एकैवाहं जगत्यत्र। एकैवाहं जगत्यत्र। द्वितीया काममापरा। द्वितीया काममापरा। द्वितीया काममापरा। द्वितीया काममापरा। पश्यैता दुष्टमय्येव। पश्यैता दुष्टमय्येव। पश्यैता दुष्टमय्येव। पश्यैता दुष्टमय्येव। विशन्त्यो मद्विभूतयः। विशन्त्यो मद्विभूतयः। विशन्त्यो मद्विभूतयः। विशन्त्यो मद्विभूतयः। ततः समस्तास्ता देव्यो। ततः समस्तास्ता देव्यो। ततः समस्तास्ता देव्यो। ततः समस्तास्ता देव्यो। ब्रह्माणि प्रमुखालयम्। ब्रह्माणि प्रमुखालयम्। ब्रह्माणि प्रमुखालयम्। ब्रह्माणि प्रमुखालयम्। तस्या देव्यास्तनौ जग्मुर्। तस्या देव्यास्तनौ जग्मुर्। तस्या देव्यास्तनौ जग्मुर्। तस्या देव्यास्तनौ जग्मुर्। एकैवासीतधाम्बिका। एकैवासीत् तदाम्बिका। एकैवासीत् तदाम्बिका। एकैवासीत् तदाम्बिका। देव्युवाच। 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 अहं विभूत्या बहुभिर्। अहं विभूत्या बहुभिर्। अहं विभूत्या बहुभिर्। अहं विभूत्या बहुभिर्। इह रूपैर्यथा स्थिता। इह रूपैर्यदा स्थिता। इह रूपैर्यदा स्थिता। इह रूपैर्यदा स्थिता। तत्संहृतं मयैकैव। तत्संहृतं मयैकैव। तत्संहृतं मयैकैव। तत्संहृतं मयैकैव। तिष्ठां याजौ स्थिरो भव। तिष्ठां याजौ स्थिरो भव। तिष्ठां याजौ स्थिरो भव। तिष्ठां याजौ स्थिरो भव। ऋषिरुवाच। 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 ततः प्रववृते युद्धम्। ततः प्रववृते युद्धम्। ततः प्रववृते युद्धम्। ततः प्रववृते युद्धम्। देव्या शुम्भस्य चोभयोः। देव्याशुम्भस्य चोभयोः। देव्याशुम्भस्य चोभयोः। देव्याशुम्भस्य चोभयोः। पश्यतां सर्वदेवानां। पश्यतां सर्वदेवानां। पश्यतां सर्वदेवानां। असुराणां च दारुणम्। असुराणां च दारुणम्। असुराणां च दारुणम्। असुराणां च दारुणम्। शरवर्षैर्षितैः शस्त्रैः। शरवर्षैः शस्त्रैः। शरवर्षैः शस्त्रैः। शरवर्षैः शस्त्रैः। तथा चास्त्रैः सुदारुणैः। तथा चास्त्रैः सुधारुणैः। तथा चास्त्रैः सुधारुणैः। तथा चास्त्रैः सुधारुणैः। तयोर्युद्धमभूद्भूयस्। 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 सर्वलोकभयङ्करम्। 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 दिव्यान्यस्त्राणि शतशो। दिव्यान्यस्त्राणि शतशो। दिव्यान्यस्त्राणि शतशो। दिव्यान्यस्त्राणि शतशो। मुमुचेयान्यथाम्बिका। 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 बभञ्जतानि दैत्येन्द्रस्। भभञ्जतानि दैत्येन्द्रस्। भभञ्जतानि दैत्येन्द्रस्। भभञ्जतानि दैत्येन्द्रस्। तत्प्रतिघातकर्तृभिः। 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 मुक्तानि तेन शास्त्राणि। मुक्तानि तेन शास्त्राणि। मुक्तानि तेन शास्त्राणि। मुक्तानि तेन शास्त्राणि। दिव्यानि परमेश्वरी। दिव्यानि परमेश्वरी। दिव्यानि परमेश्वरी। दिव्यानि परमेश्वरी। भभञ्जलीलयैवोग्र। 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 हुङ्कारोच्चारणादिभिः। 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 ततः शरशतैर्देवीं। ततः शरशतैर्देवीं। ततः शरशतैर्देवीं। ततः शरशतैर्देवीं। आच्छादयत सोऽसुरः। आच्छादयत सोऽसुरः। आच्छादयत सोऽसुरः। आच्छादयत सोऽसुरः। सापि तत्कुपिता देवी। सापि तत्कुपिता देवी। सापि तत्कुपिता देवी। सापि तत्कुपिता देवी। धनुश्चिच्छेदचेषुभिः। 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 धनुश्चिच्छेदशेषुभिः। धनुश्चिच्छेदशे चेषुभिः। सारी। छिन्ने धनुषि दैत्येन्द्रस्। छिन्ने धनुषि दैत्येन्द्रस्। छिन्ने धनुषि दैत्येन्द्रस्। छिन्ने धनुषि दैत्येन्द्रस्। तथा शक्तिमता दधे। तथा शक्तिमथा ददे। तथा शक्तिमथा ददे। तथा शक्तिमथा ददे। चिच्छेद देवी चक्रेण। छिच्छेद देवी चक्रेण। छिच्छेद देवी चक्रेण। छिच्छेद देवी चक्रेण। तामप्यस्य करे स्थिताम्। तामप्यस्य करे स्थिताम्। तामप्यस्य करे स्थिताम्। तामप्यस्य करे स्थिताम्। ततः खड्गमुपादाय। ततः खड्गमुपादाय। ततः खड्गमुपादाय। ततः खड्गमुपादाय। शतचन्द्रं च भानुमत्। शतचन्द्रं च भानुमत्। शतचन्द्रं च भानुमत्। शतचन्द्रं च भानुमत्। अभ्यधावत तां देवीम्। अभ्यधावत तां देवीम्। अभ्यधावत तां देवीम्। अभ्यधावत तां देवीम्। दैत्यानामधिपेश्वरः। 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 तस्या पतत एवाशु। तस्या पतत एवाशु। तस्या पतत एवाशु। तस्या पतत एवाशु। खड्गं चिच्छेद चण्डिका। खड्गं चिच्छेद चण्डिका। खड्गं चिच्छेद चण्डिका। खड्गं चिच्छेद चण्डिका। धनुर्मुक्तैः शितैर्बाणैः। धनुर्मुक्तैः शितैर्बाणैः। धनुर्मुक्तैः शितैर्बाणैः। धनुर्मुक्तैः शितैर्बाणैः। चर्मचार्ककरामलम्। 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 अश्वांश्च पातयामास। अश्वांश्च पातयामास। अश्वांश्च पातयामास। अश्वांश्च पातयामास। रथं सारथिना सह। रथं सारथिना सह। रथं सारथिना सह। रथं सारथिना सह। हताश्वसतदा दैत्यश्। हताश्वसतदा दैत्यश्। अतः हताश्वसतदा दैत्यश्। हताश्वसतदा दैत्यश्। அங்க விசர்க்கம் followed by S. ஹதாஸ்வசதா ஹதாஸ்வசததா தைத்யஷ் அப்படி வரணும். हताश्वसतदा दैत्यश्। हताश्वसतदा दैत्यश्। हताश्वः स तदा दैत्यश् छिन्नधन्वा विसारथिः। छिन्नधन्वा विसारथिः। छिन्नधन्वा विसारथिः। छिन्नधन्वा विसारथिः। जग्राहमुद्गरं घोरम्। जग्राहमुद्गरं घोरं। जग्राहमुद्गरं घोरं। जग्राहमुद्गरं घोरम्। अम्बिका निधनोद्यतः। अम्बिका निधनोद्यतः। अम्बिका निधनोद्यतः। अम्बिका निधनोद्यतः। चिच्छेदापततस्तस्य। छिच्छेदापततस्तस्य। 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 मुद्गरं निशितैः शरैः। मुद्गरं निशितैः शरैः। मुद्गरं निशितैः शरैः। मुद्गरं निशितैः शरैः। तथापि सोऽभ्यधावत्ताम्। तथापि सोऽभ्यधावत्तां। तथापि सोऽभ्यधावत्तां। तथापि सोऽभ्यधावत्तां। मुष्टिमुद्यम्य वेगवान्। मुष्टिमुद्यम्य वेगवान्। मुष्टिमुद्यम्य वेगवान्। मुष्टिमुद्यम्य वेगवान्। समुष्टिं पातयामास। समुष्टिं पातयामास। समुष्टिं पातयामास। समुष्टिं पातयामास। हृदये दैत्यपुङ्गवः। हृदये दैत्यपुङ्गवः। हृदये दैत्यपुङ्गवः। हृदये दैत्यपुङ्गवः। देव्यास्तं चापि सा देवी। देव्यास्तं चापि सा देवी। देव्यास्तं चापि सा देवी। देव्यास्तं चापि सा देवी। तलेनोरस्य ताडयत्। तलेनोरस्य ताडयत्। तलेनोरस्य ताडयत्। तलेनोरस्य ताडयत्। तलप्रहाराभिहतो। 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 निपपात महीतले। निपपात महीतले। निपपात महीतले। निपपात महीतले। स दैत्यराजः सहसा। स दैत्यराजः सहसा। स दैत्यराजः सहसा। स दैत्यराजः सहसा। पुनरेव ततोत्थितः। पुनरेव तथोत्थितः। पुनरेव तथोत्थितः। पुनरेव तथोत्थितः। उत्पत्य च प्रगृह्योच्चैर्। उत्पत्य च प्रगृहोच्चैर्। उत्पत्य च प्रगृहोच्चैर्। Here. Yeah. उत्पत्य च प्रगृहोच्चैर्। उत्पत्य च प्रगृह्योच्चैर्। गृह्य। उत्पत्य च प्रगृह्योच्चैर्। प्रगृह्य गृह्यो। गृह्योच्चैर्। उत्पत्य च प्रगृह्योच्चैर्। उत्पत्य च प्रगृह्योच्चैर्। उत्पत्य च प्रगृह्योच्चैर्। देवीं गगनमास्थितः। देवीं गगनमास्थितः। देवीं गगनमास्थितः। देवीं गगनमास्थितः। तत्रापि सा निराधारा। तत्रापि सा निराधारा। तत्रापि सा निराधारा। तत्रापि सा निराधारा। युयुधे तेन चण्डिका। युयुधे तेन चण्डिका। युयुधे तेन चण्डिका। युयुधे तेन चण्डिका। नियुद्धं केतदा दैत्यश्। नियुद्धं खे तदा दैत्यश्। नियुद्धं खे तदा दैत्यश्। नियुद्धं खे तदा दैत्यश् Chandika cha parasparam. Chandika च परस्परं चण्डिका च परस्परं चण्डिका च परस्परम् Chakratuh pratamam siddha. चक्रतुः प्रथमं सिद्ध चक्रतुः प्रथमं सिद्ध चक्रतुः प्रथमं सिद्ध Munivismayakarakam. मुनिविस्मयकारकं मुनिविस्मयकारकं मुनिविस्मयकारकम् Tato niyuddham suchiram. ततो नियुद्धं सुचिरं ततो नियुद्धं सुचिरं ततो नियुद्धं सुचिरं Kritva tenambika saha. कृत्वा तेनाम्बिका सह कृत्वा तेनाम्बिका सह कृत्वा तेनाम्बिका सह Utpatya brahmayamasa. उत्पाट्य भ्रामयामास उत्पाट्य भ्रामयामास उत्पाट्य भ्रामयामास Chikshepadharanitale. चिक्षेपधरणीतले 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 Sakshiptvo dharanim prapya. सक्षिप्तो धरणीं प्राप्य सक्षिप्तो धरणीं प्राप्य सक्षिप्तो धरणीं प्राप्य Mushtimudyamya vegavan. मुष्टिमुद्यम्य वेगवान् मुष्टिमुद्यम्य वेगवान् मुष्टिमुद्यम्य वेगवान् Abhyadhavata dushtatma. अभ्यधावत दुष्टात्मा अभ्यधावत दुष्टात्मा अभ्यधावत दुष्टात्मा Chandika nidhanechaya. Chandika निधनेच्छया चण्डिका निधनेच्छया चण्डिका निधनेच्छया Tamayantam tato devi. तमायान्तं ततो देवी तमायान्तं ततो देवी तमायान्तं ततो देवी Sarvadaityajaneshwaram. सर्वदैत्यजनेश्वरं सर्वदैत्यजनेश्वरं सर्वदैत्यजनेश्वरम् Jagatyam patayamasa. जगत्यां पातयामास जगत्यां पातयामास जगत्यां पातयामास Bhittva shulena vakshasi. भित्त्वा शूलेन वक्षसि भित्त्वा शूलेन वक्षसि भित्त्वा शूलेन वक्षसि Sagatasu papatorvyam. सगतासुः पपातोर्व्यां सगतासुः प्रपपातोर्व्यां सगतासुः पपातोर्व्यां Devi shulagravikshatah. देवी शूलाग्रविश्वतः विक्षतः देवी शूलाग्रविक्षतः देवी शूलाग्रविक्षतः Chalayan sakalam prithvim. चालयन् सकलान् पृथ्वीं चालयन् सकलान् पृथ्वीं चालयन् सकलान् पृथ्वीं Sabdidhipam saparvatam. साब्धिद्वीपां सपर्वतां साब्धिद्वीपां सपर्वतां साब्धिद्वीपां सपर्वतां Tatah prasannamakhilam. ततः प्रसन्नमखिलं ततः प्रसन्नमखिलं ततः प्रसन्नमखिलं Hate tasmin duratmani. हते तस्मिन् दुरात्मनि हते तस्मिन् दुरात्मनि हते तस्मिन् दुरात्मनि Jagat swastyamati vapa. जगत् जगत्स्वास्थ्यमतीवाप जगत्स्वास्थ्यमतीवाप जगत्स्वास्थ्यमतीवाप। निर्मलं चाभवन्नभः। निर्मलं चाभवन्नभः निर्मलं चाभवन्नभः निर्मलं चाभवन्नभः। उत्पातमेघाः सोल्काये। उत्पातमेघाः सोल्काये उत्पातमेघाः सोल्काये उत्पातमेघाः सोल्काये। प्रागासंस्ते शमं ययुः। प्रागा संस्ते शमं ययुः प्रागा संस्ते शमं ययुः प्रागा संस्ते शमं ययुः। सरितो मार्गवाहिन्यः। सरितो मार्गवाहिन्यः सरितो मार्गवाहिन्यः सरितो मार्गवाहिन्यः। तथा संस्तत्र पातिते। तथा संस्तत्र पातिते तथा संस्तत्र पातिते तथा संस्तत्र पातिते। ततो देवगणाः सर्वे। ततो देवगणाः सर्वे ततो देवगणाः सर्वे ततो देवगणाः सर्वे। हर्षनिर्भरमानसाः। हर्षनिर्भरमानसाः हर्षनिर्भरमानसाः हर्षनिर्भरमानसाः। बभूवुर्निहते तस्मिन्। बभूवुर्निहते तस्मिन् बभूवुर्निहते तस्मिन् बभूवुर्निहते तस्मिन्। गन्धर्वा ललितं जगुः। गन्धर्वा ललितं जगुः गन्धर्वा ललितं जगुः गन्धर्वा ललितं जगुः। अवादयंस्तथैवान्ये। अवादयंस्तथैवान्ये अवादयंस्तथैवान्ये अवादयंस्तथैवान्ये। ननृतुश्चाप्सरो गणाः। ननृतुश्चाप्सरो गणाः ननृतुश्चाप्सरो गणाः ननृतुश्चाप्सरो गणाः। बभुः पुण्यास्तथा वाताः। बहुः पुण्यास्तथा वाताः बहुः पुण्यास्तथा वाताः बहुः पुण्यास्तथा वाताः। वातास्। वाताः बहुः पुण्यास्तथा वाताः बहुः पुण्यास्तथा वाताः बहुः पुण्यास्तथा वाताः। सुप्रभो भूद्दिवाकरः। सुप्रभो भूद्दिवाकरः सुप्रभो भूद्दिवाकरः सुप्रभो भूद्दिवाकरः। ॐ श्रीजगदम्बार्पणमस्तु। ॐ श्री जगदम्बार्पणमस्तु। श्री गुरुभ्यो नमः। श्री मात्रे नमः।